ॐ तदेव विष्णो तथावारो विचत्रं विष्णो एव च योगस्य करणं चैव सर्वं विष्णुमयं जगत्। हरे ॐ विष्णो विष्णो विष्णो। ॐ नमः परमात्मने त्रिपुराय पुरुषोत्तमस्य विष्णोराज्ञा प्रवर्तमानस्य अद्य ब्राह्मणो अहें द्वितीयप्राणार्धे श्रीश्वेतवाराहकल्पे वैवस्वत्मन्वन्तरे प्राप्ते अष्टादशसप्तमे कलियुगे कलिप्रथमचरणे जम्बूद्वीपे भारतवर्षे भरतखण्डे आर्यावैवर्तक उत्तरप्रदेशे गोरखपुरनगरे अद्य समय मातृकाचार्य स्थाने पिङ्गलनामाङ्कः संवत्सरे श्री सूर्यदक्षिणान्ने मासानां मासोत्तमे मासे मार्गशीर्षमासे कृष्ण।